सांसर्गिक पातक ज्ञाताज्ञात दुरित क्षयद्वारा धर्मार्थ काम मोक्ष पुरुषार्थ चतुष्टय सिद्ध्यर्थं श्री विश्वेश्वर सांब सदाशिव कृपा प्रसाद द्वारा समस्त उत्तर प्रदेश वासिनां अभ्युदय उत्कर्ष कामनया सकल राजकीय कार्याणां सफल संचालनार्थं श्री विश्वेश्वर सांब सदाशिव कासिनी दयान संवासन्तमया गिरिसन्ता जामिकुङ्गिरिसन्तहते विभर्गतवे शिवाङ्गिरिधृतां कुरु माहि पुंसीः कुरु जगता शिवेन वचसा नीलग्रीवो विलोहितः उदैनं गोपा सदृष्टो मृडजातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मेढुगे अथोजे असत्वा तेभ्यो करन्नमः प्रमुञ्च धन्वन त्वमुभयोराज्ञोर्जाम्बाजास्ते हतैकवः भगवो पपा विजयन् धनुः कपर्दिनो विशल्यो बाणवाम् उत अनेजन्नतया बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्वकं मानौ क्षन्तमुतमानौक्षितं मा मानोपदी समातरं मानः प्रियास्तन्वो रुद्ररीरिकः मानस्तोकेतनये मान आयुगिमानो अश्वे कुरीरिकः मानो पीलान्द्रभामिनो वधीर्हविपन्तः हवामहे नमो हिरण्यबाहवे सेनान्ये दिशां च पदये नमो नमो वृक्षेभ्यो हरिकेभ्यः पदये नमो नमः सत्पिञ्जराय तुगीमते पतीनां पदयो नमो नमो हरिकेशाय पवीतिने पुष्टानां पदये नमो नमो वपुषाय व्याधिने नान्नां पदये नमो नमो भवच्चेते पदये नमो नमो रुद्राय ततायिने क्षेत्राणां पदये नमो नमः सूताय हन्ते पदये नमो नमो रोहिताय तवते वृक्षाणां पदये नमो नमो भुवन्तये वारिमगिताय उगरीणां पदये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पदये नमो नमो उच्चैर्भोगाय क्रन्दयते पतीनां पदये नमो नमः कृष्णाय दया धावते सत्वनां पदये नमो नमः सहमानाय निव्याधिनां पदये नमो नमो निखङ्गिणे ककुभाय सेनानां पदये नमो नमो निचेरवे परिचराय पदये नमो नमो वञ्चते परिवञ्चते सायूनां पदये नमो नमो निखङ्गिणे तस्कराणां पदये नमो नमः श्रीगायभ्यो जिगाकुशतो मुषतां पदये नमो नमो श्रीमद्भ्यो नक्तञ्चरभ्यो विकृन्तानां पदये नमः नमः कुलुञ्चानां पदये नमो नमः ऐकुमद्भ्यो धन्वायभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयसतो सर्वचवो नमो नमो विचतो विद्यवचवो नमो नमः स्ववद्भ्यो जागर्वचवो नमो नमः शयानेभ्य आसीनेभ्यश्च वो नमः। ॐ रत्नैश्वर्यै नमः। सर्वोपचारार्थे गन्धाक्षतपुष्पाणि समर्पयामि दीपज्योतिषे नमः। पदापहारं वाराणसीपुरपतिं भज विश्वनाथं तव तत्त्वं न जानामि कीदृशोऽसि महेश्वर यादृशोऽसि महादेव तादृशाय नमो नमः।